प्रिय प्रेक्षकाः नमस्ते। अत्र मेल्पत्तूर् नारायणभट्टवादेन विरचितात् श्रीमन्नारायणीयात् अष्टाङ्गयोगः तत्सिद्धिप्रकारश्च इति चतुर्थदशकात् समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एदि मुक्तदां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा। अथ श्लोकस्य अस्य पदच्छेदः। तत्र वा तव पदे अथवा वसन् प्राकृतप्रलये एदि मुक्तदां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डम् ओजसा। अथ श्लोकस्य अस्य अन्वयः। तत्र वा अथवा तव पदे वसन् प्राकृतप्रलये मुक्तदाम् एदि अथवा स्वेच्छया पुरा खलु ओजसा जगदण्डं संविभिद्य विमुच्यते। अथ श्लोकस्य अस्य सारांशः। स्वयं योगी ब्रह्मलोके अथवा वैकुण्ठे ससुखं वसन् कल्पान्तकाले समागते सति सायुज्यं मोक्षं प्राप्नोति। इतरे एतदर्थं स्वेच्छया स्वशक्त्या वा ब्रह्माण्डं छित्त्वा मोक्षं प्राप्नोति च। धन्यवादः।